ओम मानस्तोके धनजेमान आयुष्मानो घोषमानो अश्वेश्वरीरिषः वीरान्मानो रुद्रभामितो दिरविष्णुन्तो नमसा विधेमते सौभाग्यशुभदे देवी सर्वमङ्गलदायिने हरिद्रान्तिप्रदर्शयामि गृहाण परमेश्वर आजनेते पराजने दूर्वारोहं च पुष्पिने हृदाश्च पुण्डरीकानि समुद्रस्य गृहाय मे अक्षदां धारयामि रूपां पुष्पं वेदा पुष्पवान् प्रजावान् पशमान् भवति चन्द्रमा वापां पुष्पं पुष्पवान् प्रजावान् पशमान् भवति या एवं वेद योपामायतनं वेद आयतनवान् भवति राजाधिराजाय प्रसय्य साहिने नमो वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो दधातु कुबेराय वै श्रवणाय महाराजाय नमः पर्याप्त्यानन्तरायाय सर्वस्तोमो जिनात्रमुत्तममहर्भवति सर्वस्याप्त्यै सर्वस्य चित्ते सर्वदेवतेनाप्नोति सर्वं जयते यो वेदादौ सरप्रोक्तो यो वेदादौ सरप्रोक्तो वेदान्ते प्रतिष्ठितः तस्य प्रगतलीनस्य परस्य महेश्वरः परेण नागं निहितं गुहायां विराजते तद्यतयो विशन्ते वेदांत विज्ञान सुनिश्चितार्थ संन्यास योगादिशुद्धसत्त्वाः ते ब्रह्मलोके परान्तकाले परामृतात् परिमुच्यन्ते सर्वे दखलं विपापं परमेश भूतं यत्पुण्डरीकं पुरमद्य सद्गस्तं तत्राविदखलं गगनं विशोगस्तस्मिन्निरन्तस्तदुपाधितव्यं यो वेदादोऽसुरं प्रोक्तो वेदान्ते प्रतिष्ठितः तस्य प्रकृतलीनस्य यः परस्य महेश्वरः विशदे भवरोगिणां विदये सर्वविद्यानां दक्षिणामूर्तये नमः त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव मम देवदेवा जगद्गुरुदेवताभ्यो नमः वेदोक्तकर्पूरनीराजनं दर्शयामि वेदान्ते प्रतिष्ठितः तस्य प्रकृतलीनस्य यः परस्य महेश्वरः यो वेदादौ सर्वप्रोक्तो वेदान्ते तस्य महेश्वरः मानुषेभ्यः ओम जिगातु भेषजं शन्नो अस्तु द्विपदे चतुष्पदे ओम शांति शांति शांतिः ओम मानस्तोके धनजेमान आयुष्मानो घोषमानो अश्वेश्वरीरिषः वीरान्मानो रुद्रभामितो वजिर्हविष्मन्तो नमसा विधेमते भस्मान् धारयामि सौभाग्यशुभदे देवी सर्वमङ्गलदायिने हरिद्रान्तिप्रदर्शयामि गृहाण परमेश्वर आजनेते पराजने दूर्वारोहन्ति पुष्पिणीनि हृदाश्च पुण्डरीकानि समुद्रस्य गृहाय मे योपां पुष्पं वेदा पुष्पमान् भवति चन्द्रमा वापां पुष्पं पुष्पवान् प्रजावान् पशमान् भवति या एवं वेद योपामायतनं वेद आयतनवान् भवति राजाधिराजाय प्रसय्य स्वरणे नमो वै श्रवणाय कुर्महे समे कामान् कामकामाय कामेश्वरो वै श्रवणो ददातु कुबेराय श्रवणाय महाराजाय नमः पर्याप्त्यानन्तराय सर्वस्तोमो जिरात्रमुत्तममहर्भवति सर्वस्याप्त्यै सर्वस्य चित्तै सर्वदेवतेनां सर्वलोकानां विशदे भवरोगिणां हृदये सर्वविद्यानां दक्षिणामूर्तये नमः गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः
गुरवे नमः जगद्गुरुदेवता विद्युत्तं मेलो जगत्पूर्णनीराजनं दर्शयामि फला पुष्पाय पुष्पिने बृहस्पति प्रसूदास्थानो मुञ्चन्त गुंहसः आयुष्यमस्तु आरोग्यमस्तु धनधान्य समृद्धिरस्तु श्री गुरुदेवता संपूर्ण अनुग्रह प्राप्तिरस्तु नामहेरणाय चिक्षेयोगशिवद मोरसस्तस्य भाग्यतेनः शतीरेवमादरः तस्मारङ्गमामूयस्य क्षयाजन्मतः आमोजनयताचनः गुरुदेवता प्रीत्यर्थं शुद्धोदकस्नानं समर्पयामि ओम मानस्तोकेतन जयमान आयुष्मानो घोषमानो अश्वीशुरीरिषः ओम मानस्तोकेतन जयमान आयुष्मानो घोषमानो अश्वीशुरीरिषः वीरान्मानो रुद्रभामिजोवधिर्हविष्मन्तो नमसा विधेमते गुरुदेवता प्रीत्यर्थं भस्मान् धारयामि ग्रहाण परमेश्वर आयनेते परायणे दूर्वा रोहंस पुष्पिणे हृदाश पुण्डरीकानि समुद्रस्य ग्रहाय मे लोपां पुष्पं वेदा पुष्पवान् प्रजावान् वृषमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् या एवं वेदा योपामायतनं वेदा आयतनवान् भवति तुलसी शालू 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 मतलब शाले लेती होता है इधर मेले होता है त्यागे नैके अमृतत्वमानशुः अरेण नाकं निहितं गुहायां विभ्राजते तज्जतयो विशन्ति वेदांत विज्ञान सुनिश्चितार्था संन्यास योगाशुदे शुद्धसत्त्वाः ते ब्रह्मलोके रुपरान्तकाले पूजा मैडम गुरवे सर्वलोकानां विदते भवरोगिणां विदते सर्वविद्यानां दक्षिणामूर्तये नमः गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्री गुरवे नमः जगद्गुरुदेवताभ्यो नमः वेदोक्तकर्पूरनीराजनं दर्शयामि रक्षां धारयामि यो वेदादौ सरप्रोक्तो वेदान्ते च प्रतिष्ठितः So you are cardiologist or surgeon? Cardiologist. How long will it take to do the procedure? 30 minutes. 30 minutes. If it is a single vessel, 30 minutes. It is only for the angiogram? Angiogram, if it is easy, 3 to 5 minutes. Because I have witnessed now next it is only one within 30 minutes. The size depends. One patient usually 3.5 to 4 proximal. If it exceeds beyond that, what it is? The size. Some like that. ऊर्जेदातनः महेरणाय चक्षुषे यो पश्यपदमोरसस्तस्य भाजे देहनः उषधेरिव मातरः तस्मारङ्गमामो यस्य क्षयाय जन्मथा आपूजनयदाचनः देवदेव नमस्तुभ्यं पुराणपुरुषोत्तमा साङ्गोपाङ्गमिदं स्नानं कल्पयामि सुरोत्तमा गुरुदेवता प्रीत्यर्थं शुद्धोदकस्नानं समर्पयामि तच्छयोरा वृणीमहे गातुं यज्ञाय गातुं यज्ञपदये दैवेली स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातुभेषुचं शन्नो अस्तु द्विपदे एषं चतुष्पदे ॐ शान्तिः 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 ॐ मानस्तोकेतन जयमान आयुष्मानो घोषमानो अश्वीशुरीरिषः वीरान्मानो रुद्रभामितोऽधिरविष्मन्तो नमसा विधेमते सौभाग्यशुभदे देवी सर्वमङ्गलदायिने हरिद्रान्ते प्रदर्शयामि ग्रहान् परमेश्वर
आजनेते पराजने दूर्वारोहन्त पुष्पिणी हृदाश्च पुण्डरीकानि समुद्रस्य गहाय मे योपां पुष्पं वेद पुष्पवान् प्रजावान् पशमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशमान् भवति या एवं वेद योपामायतनं वेद आयतनवान् भवति राजाधिराजाय प्रसय्यसाहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो दधातु వెంకటేశ దేవుడు మనాలి